ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः सर्वजनं मे वशमो नय स्वाहा ॐ ऐं ह्रीं श्रीं श्रीमात्रेन्मजवशैत्यैकरूपिणी ॐ नमः शिवोय भूं वों वों श्रीगुरुभ्यो नमः अगिलचल्लवेणुगोपालदत्तात्रेय स्वामिने नमों श्रां ं जां मयीं ॐम द्रं गणं ॐ नमः शिवाय वेणुदत्तात्रेय नमः ॐ ऐन्द्रौ भ्रूं श्रीं वेणुदत्तलक्ष्मीदेव्यै नम ॐ ह्रीं रौं ह्रीं रां विष्णुशक्तये नमः ॐ श्रीविष्णुदेवौय नमः श्रीविष्णुशतनामस्तोत्रं नारदौ वाच वासुदेवं ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं स्वरागं गुण्डरीकाठं नृसिंहं नरकान्तकम् अव्यक्तं विष्णुमनन्तमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकम् चक्रपाणिं गदापाणिं जङ्गपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवम् श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दयोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतम् हिण्यतनुसकाशं सूर्यायुत सभु मेघश्याम चुर्बा कुशल कमल ज्योतिपमंवस्थित सर्वज्ञस्थम सर्वोमुखम ज्ञान कूटस्थमचल ज्ञानदं परमं प्रभुं यो देशम योगनिष्टातम योगिनम योगरूपिणम ईश्वरम सर्वभूतानाम वन्दे भूतमयम् प्रभुम इति नाम जतम देव्यम वैष्णवम खलु पापहं व्यासेन कथितं पूर्वम सर्व पाप प्रणाशनम एप्पटे प्रातः वैष्णवो नरह सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः इति श्रीविष्णुपुराणि श्रीविष्णुशतनामस्तोत्रम् സമ്പൂർണം ഓണവേ നമ ഓ നമോ നാരായം നമോ നാരായം നമോ നാരായണായണുക്കവ്യം ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वागारं गगनसदृजं मेघवन्नं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगे वृद्यानगम्यो वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं तवकम् पूर्वत मं हरि पातो पश्चाचक्रे च दक्षिणेष उत्तर पाशो विष्णु सर्वत ओनंद अदस्तामृत्सदा पदौ पारोजंग्रृहे जंगे पातु, पातु, पातु जनादन जानुनी जगन्नाद पात्रक्रम वोरो पा तो वृषे केशक पृष्ठ पा मय पा मानंदम गुक्षिराक्षसमर्दन दामोद मे हृदय वक्त केसरी कर मे काल आराते भुजौ भक्ताजन कंठं कालांबुनश्या स्कंदौं सवर्दन नारायणों व्यासा व्या कन्नौभन कपोले पादु वैगुंठो जिह्वां पा तो दयानिधि हाँ दशा से हम तेत्रे मे भ्रुवो मे पा भूमिशोललाटमदाच्युता मुखम मे पा गोविंदवाहन मंशेषाई सर्वेभ्यो व्याभ्यो भक्तवत्ल दिशाचाजलेम सर्वेभ्यो दुरीतेभ्य पातुवाम पुषोत्तम श्रीविष्णुकवचं सर्वमङ्गलदायकम् सर्वरोगप्रशमनं सर्वशत्रुविनाशनं श्रीविष्णुकवचंगलदायकम् सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् श्रीविष्णुकवचं सर्वमङ्गलदायकम् सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् इट इज विष्णु गवजम संपूर्णम लोका समस्ता दुकिनो भवन्तु लोका समस्ता दुकिनो भवन्तु लोका समस्ता दुकिनो भवन्तु ओम शांति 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 स्वस्ति